कुलम् विष्णुभक्त्युदकं शुद्धं वन्दे श्रीविखनोर्णवम् नारायणस्य यस्यात्मा विखना इति वर्धते वेदवेदाङ्गतत्त्वज्ञं तं वन्दे विखनो मुनिम् श्रावणे मासि सम्भूतं श्रवणे शुक्लपक्षके पद्मनाभमनोजातं विष्णुपूजा विशारदम् कुशासने समासीनम् ऊर्ध्वपुण्ड्रः पवित्रकम् किरीटहाराभरणकुण्डलाङ्गदभूषितम् शिखायज्ञोपवीताभ्याम् त्रिदण्डेन विराजितम् वरदाभयहस्तं च शङ्खचक्रधरं प्रभुम् पद्मं च दक्षिणे हस्ते दारिणं पीतवाससम् कमण्डलुगठाभ्यां वै ब्रह्मर्षिगणसेवितं तुलसीपद्ममालाभिस्तपसा च सुशोभितम् पारमात्मीकमन्त्रज्ञं विखनो मुनिमाश्रये शङ्कारिं वरदाभयोद्धृतचतुर्भागम्